ॐ नमो नारायणाय। दशकं 51 अगासुरनिग्रहः वनभोजनं च। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिप्रगेतरां समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदीश जेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं रजः महर्षयः पुलकधरैकलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाध्वले तले पशून् विभो भवति समं कुमारकैः अगासुरोऽन्यरुणदगाय वर्तनी भयानकः सपदि शयानक आकृतिः महाचलप्रतिमतनोर्गुहानिभप्रसारित प्रथितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारका किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्व तत्तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुं गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्तमास्थितं महासुरप्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले ननुर्तुरथो जगुत्सुराः सविस्मयैकमलभवादिभिः सुरैः अनुद्धृतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशाम् उपेयुषी स्वकैर्भवान् अतनुत भोजनोत्सवम् विषाणिकामपि मुरलीं नितम्बके निवेशयन् कबलधरः कराम्बुजे प्रहासयन् कलवचनैकुमारकान् बुभोजित त्रिदशगणैर्मुदानुतः सुखाशनन्त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि माम्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।